चकारोच्चारणे चकारोच्चारणे च कश्चन विवादः पश्यतु च छ ज झ ञ इति केचित् दन्तमूलस्य समीपे उच्चारणस्थानमिच्छन्ति केचन तु च छ ज झ ञ इति इतोपि पृष्ठतः उच्चारणस्थानमिच्छन्ति तत्र नासिकावरोधे ञकारोच्चारणे शब्दः आयात्येवेति केचन केचिद्वदन्ति परन्तु अस्मिन् प्रयोगे अहं प्रदर्शयामि न तथेति पश्यतु ह्यङ् इत्यत्र ञ इत्यस्ति तत्र इति नासिकायाः ध्वनिरागच्छति नासिकायाम् अवरुद्धायां ध्वनिर्नायात् पश्यामः